अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगमित्तमाह। श्रीभगवानुवाच मय्यावेशमनो ये वां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयाः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवत्पिरव्याप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्यत्तं मृत्युसंसारसागरात् भवामि न चिरत्पार्था मय्यावेशितचेतसां मय्येव मन आदस्व मयि बुद्धिं निवेशयः निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः अत चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छान्तुं धनञ्जय अभ्यास्यस्य समर्थोऽसि मत्कर्म परमो भव मदर्ममपि कर्माणि कुर्वन् सिद्धिवाप्स्यसि अत इत्यदप्यसक्तोऽसि कर्तृमद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुर्यातात्मवान् श्रेयो हि ज्ञानमभ्यासज्ञानध्यानं विशिष्यते ध्यानत्कर्मफलत्यागं त्यागिच्छान्तिरनन्तरम् अद्वेष्ट सर्वभूतानां मैत्रं कर्ण एव च निर्ममो निरहङ्कारं समदुःखसुखक्षमी सन्तुष्टं सततं योगी यतात्मा दृढनिश्चयाः मय्यर्पितमनो बुद्धिः